शिवशक्त्या युक्तो विधिभवति प्रभवितुम् न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि हतस्वामाराध्यं हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यः प्रभवति तनीयां सम्पांसुं तव चरणपङ्केरुहभवम् विरिञ्चिः सञ्चिन्वन् विरचयति लोकानविकलम् वहत्येनं शौरिः कथमपि सहस्रेण शिरसाम् हरः संशुद्ध्यैनं भजति वसितो धूलनविधिम् अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्यस्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणिगुणनिका जन्मजलधौ निमग्नानां द्रष्टा मुररिपुवराहस्य भवति वरण्यपाणिभ्यामभयवरदो दैवतगणस्त्वमेका नैवासि प्रकटितवरा भीत्यभिनया भयात्रातुं दातुं फलमपि च वाञ्छा समधिकम् शरण्ये लोकानां तव हि चरणावेव निपुणौ हरिस्वामाराध्या प्रणतजन सौभाग्यजननी पुरानारी भूत्वा पुररिपुमपि क्षोभमनयत् स्मरोमि त्वां नत्वा रतिनयनलेखेन वपुषा मुनीनामप्यन्तः प्रभवति हि मोहाय महताम् धनुः पौष्पं मौरी मधुकरमयी पञ्चविशिखा वसन्तः सामन्तो मलयमरुदायोधनरथः तराप्येकः सर्वं हिमगिरिसुते कामपि कृपाम् अपां गात्ते लब्ध्वा जगदिदमनङ्गो विजयते वनत्काञ्चीधामा करिकलपकुम्भस्तननता परिक्षीणा मध्ये परिणतशरश्चन्द्रवदना धनुर्बाणान् पाशां सृणिमपि ददाना करतलैः पुरस्तादास्ताम्ना पुरमधितुराहो पुरुषिका सुधा सिन्धोर्मध्ये सुरविटपिवाटी परिवृते मणिद्वीपे दीपो पवनपति चिन्तामणिगृहे शिवाकारे मञ्चे परमशिव पर्यङ्कनिलयाम् भजन्ति त्वां धन्या कतिचन चिदानन्दलहरीम् महीं मूलाधारे कमपि मणिपूरे हुतमहम् स्थितं स्वादिष्ठाने हृदि मरुतमाकाशमुपरि मनोभिभ्रूमध्ये सकलमपि विद्वा कुलपदम् सहस्रारे पद्मे सह रहसि पत्या विहरसे सुधाधारासारैश्चरणयुगलान्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नाय महसः अवाप्य स्वां भूमिं भुजगनिभमद्युष्टबलयाम् स्वमात्मानं कृत्वा स्वविशिकुलपुण्ये कुहरिणी चतुर्विश्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भोर्नवभिरपि मूलः प्रकृतिभिः चतुश्चत्वारिंशद्वसुदलकलाशत्रिवलया त्रिरेकाभिः सार्धं तव शरणकोना परिणता त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुम् कवीन्द्राकल्पन्ते कथमपि विरिञ्चि प्रभृतयः यदा लोकौ सूक्त्यादमरललनायान्ति मनसा तपोभिर्दुष्प्रापामपि गिरिशसायुज्यपदवी नरं वर्षीयांसं नयनविरसं नर्मसुजडम् तवापाङ्गालोके पतितमनुधावन्ति शतशः गलद्वेणी बन्धा कुचकलशविस
क्षितौ षट्पञ्चाशद्विषमधिकपञ्चाशदुदके हुताशे द्वाषष्टिश्चतुरधिकपञ्चाशदनिले दिवि द्विषट्त्रिंशन् मनसि च चतुष्षष्टिरितिये मयूखास्तेषामप्युपरि तव पादाम्बुजयुगम् शरज्योत्स्ना शुद्धाम् शशियुतजटाजूटमकुटाम् वरत्रासत्राना स्फटिकतटिका पुस्तककराम् सकृन्नत्वा नत्वा कथमिव सताम् सन्निदधते मधुक्षीरा द्राक्षा मधुरीनापणितयः कवीन्द्राणाम् चेतः कमलवनबालातपरुचिम् भजन्ते ये सन्तः कतिचिदरुणामेव भवति विरिञ्चिः प्रेयस्या करुणतर-शृङ्गारलहरी गभीराभिर्वाग्भिर्विदधति सताम् रञ्जनममी सवित्रीभिर्वाचाम् शशिमणिशिलाभङ्गरुचिभिः वशिन्याद्याभिस्त्वाम् सह जननि सञ्चिन्तयति यः सकर्ता काव्यानाम् भवति महताम् भङ्गिरुचिभिः वचोभिर्वाग्देवी वदनकमलामोदमधुरैः तनुच्छायाभिस्ते तरुणतरणि श्रीसरणिभिः दिवम् सर्वामुर्वीमरुणिमणिमग्नाम् स्मरति यः भवन्तस्य त्रस्यद्वनहरिणशालीननयना सहोर्वश्या कतिकदिन गीर्वाणगणिका मुखम् बिन्दुम् कृत्वा कुचयुगमधस्तस्य तदधो हरार्धम् ध्यायेद्यो हरमहिषिते मन्मदकलाम् ससद्यः संक्षोभम् नयति वलिता इत्यतिलघु त्रिलोकीमप्याशु भ्रमयति रवीन्दुस्तनयुगाम् किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामादत्ते हिमकरशिलामूर्तिमिव यः ससर्पाणाम् दर्पम् शमयति शकुन्ताधिप इव ज्वरक्लुष्टान् दृष्ट्वा सुखयति सुधाधारशिरया तटिल्येका तन्वीम् तपनशशिवैश्वानरमयीम् निषण्णाम् षण्णामप्युपरि कमलानाम् तव कलाम् महापद्माटव्याम् हृदि कमलमायेन मनसा महान्तः पश्यन्तो ददति परमानन्दलहरी भवानि त्वम् दासे मयि वितर दृष्टिम् सकरुणाम् इति स्तोतुम् वाञ्छन् कथयति भवानि त्वमिति यः तदैव त्वम् तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदाम् त्वया हृत्वा वामम् वपुरपरितृप्तेन मनसा शरीरार्धम् शम्भोरपरमपि शङ्के हृतमभूत् यदेतत्त्वद्रूपम् सकलमरुणाभम् त्रिनयनम् कुचाभ्यामानम्रम् कुटिलशशिचूडालमकुटम् जगत्सूते दाता हरिरवति रुद्रक्षपयते तिरस्कुर्वन्नेतत्स्वमपि वपुरीश स्थिरयति सदा पूर्वः सर्वम् तदिदमनुगृह्णाति च शिवः तवाज्ञामालम्ब्य क्षणचरितयोर्भ्रूलतितयोः त्रयाणाम् देवानाम् त्रिगुणजनितानाम् तव शिवे भवेत् पूजा तव चरणयोर्या विरचिता तदा हि त्वत्पादोद्वहनमणिपीठस्य निकटे स्थिता हेते शश्वन्मुकुलितकरोत्तम् समकुटा विरिञ्चित् पञ्चत्वम् व्रजति हरिराप्नोति विरतिम् विनाशम् कीनाशो भजति धनदो याति निधनम् विरन्द्री माहेन्द्री विततिरपि सम्मेलितदृशा
महासंहारेऽस्मिन् विहरति सति त्वत्पतिरसौ जपो जल्पः शिल्पम् सकलमपि मुद्रा विरचना गतिप्रादक्षिण्यक्रमणमशनाद्याहुतिविधिः प्रणामः संवेशः सुखमखिलमात्मार्पणदृशा सपर्यापर्यायस्तव भवतु यस्मे विलसितम् सुधामप्यस्वाद्या प्रतिभयजरा मृत्युहरिणीम् विवर्ध्यन्ते विश्वे विदिशतमगाद्यादिदिशदः करालम् यच्छेलम् कबलितवतः कालकलना न शम्भोस्तन्मूलम् तव जननि ताटङ्कमहिमा किरीटम् वैरिञ्चम् परिहर पुरः कैटवविदः कठोरे कोटीरे स्थलसि जहि जम्बारिमकुटम् प्रणाम्रे श्वेतेषु प्रसवमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते स्वदेहोद्भूताभिर्वृणविरणिमाद्याभिरभितो निषेव्ये नित्ये त्वामहमिति सदा भावयति यः किमाश्चर्यम् तस्य त्रिनयनसमृद्धिम् तृणयतो महासंवर्ताग्निर्विरचयति नीराजनविधिम् चतुष्षष्ट्या तन्त्रैः सकलमतिसन्धाय भुवनम् स्थितस्तस्तसिद्धिः प्रसवपरतन्त्रैः पशुपतिः पुनस्त्वन्निर्बन्धादखिल पुरुषार्थैकघटना स्वतन्त्रम् ते तन्त्रम् क्षितितलमवातीतरदिदम् शिवः शक्तिः कामः क्षितिरतनभिः शीतकिरणः स्मरोऽहं सशक्रस्तदनु च परामारहरयः अमीवृल्लेखाभिस्तिसुनिरवसानेषु घटिता भजन्ते वर्णास्ते तव जननि नामावयवताम् स्मरं योनिम् लक्ष्मीम् त्रितयमिदमादौ तव मनो निधायैके नित्ये निरवधि महाभोगरसिका भजन्ति त्वाम् चिन्तामणिगुणनिबद्धाक्षवलयः शिवाग्नौ जुह्वन्तः सुरविकृतधाराहुतिशतैः शरीरत्वम् शम्भो शशिमिहिरवक्षोरुहयुगम् तवात्मानम् मन्ये भगवति नवात्मानमनघम् अतः शेषः शेषीत्ययमुभयसाधारणतया स्थितः सम्बन्धो वाम् समरसपरानन्दपरयोः मनस्त्वम् यो मत्वम् मरुदसि मरुत्सारधिरसि त्वमापस्त्वम् भूमिस्त्वयि परिणतायाम् न हि परम् त्वमेव स्वात्मानम् परिणमयितुम् विश्ववपुषा चिदानन्दाकारम् शिवयुवति भावेन विभृशे तवाज्ञाचक्रस्तम् तपन शशिकोटिद्युतिधरम् परम् शम्भुम् वन्दे परिमिलितपार्श्वम् परजिता यमाराध्यन् भक्त्या रविशशिशुचीनामविषये निरालोके लोके निवसति हिमालोकभुवने विशुद्धौ ते शुद्धः स्फटिकविशदम् व्योमजनकम् शिवम् सेवे देवीमपि शिवसमानाम् व्यवसिताम् ययोकान्त्या यान्त्या शशिकिरणसारूप्यसरणे विलुप्तान्तर्ध्वान्ता विलसति चकोरीव जगति समुन्मीलः संवित् कमलमकरन्दैकरसिकम् भजेऽहं सद्वन्द्वम् किमपि महताम् मानसचरम् यदा लाभादष्टादशगुणितविद्यापरिणतिः यदा दत्ते दोषात् गुणमखिलमद्यः पय इव तव स्वाधिष्ठाने हुतमहमधिष्ठाय निरतम् तमीडे संवर्तम् जननि महतीम् ताम् च समयाम्
यदा लोके लोकान् दहति महति क्रोधकलिते दयाद्राया दृष्टिः शिशिरमुपचारम् रचयति तटित्वन्तम् शक्त्यातिमिरपरिपन्तिः स्फुरनया स्फुरन्नानारत्नाभरणपरिणतेन्द्रधनुषम् तव श्यामम् मेघम् कमपि मणिपूरैकशरणम् निषेवे वर्षन्तम् हरमिहिरतप्तम् त्रिभुवनम् तवाधारे मूले सहसमयास्य परया नवात्मानम् मन्ये नवरसमहाताण्डवनटम् उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयया सनाथाभ्याम् दग्धे जनक जननी मज्जगदिदम् गतैर्माणिक्यत्वम् गगनमणिभिः सान्द्रघटितम् किरीटम् ते हैमम् हिमगिरिसुते कीर्तयति यः सनीडे यच्चायाच्चरणशकलम् चन्द्रशकलम् धनुःशौनासीरम् किमिति न निबध्नाति दिशनाम् दुनोदुग्ध्वान्तम् न स्तुलितदलितेन्दीवरवनम् घनस्निग्धश्लेक्षम् चिकुरनिकुरुम्बम् तव शिवे यदीयम् सौरभ्यम् सहजमुपलब्धुम् सुमनसो वसन्तस्मिन् मन्ये वरमदनवाटी विटपिनाम् तनोतु क्षेमम् नस्तव वदन सौन्दर्यलहरी परिवाहस्रोतः सरणिरिव सीमन्तसरणिः वहन्ती सिन्दूरम् प्रबलकबरी भारतिमिरा द्विषावृन्दैर्बन्दीकृतमिव नवीनार्ककिरणम् अरालैः स्वाभाव्या दलिकलभसश्रीविरलकैः परीतम् ते वक्त्रम् परिहसति पङ्केरुहरुचिम् दरस्मेरे यस्मिन् दशनरुचिकिञ्जल्गरुचिरे सुगन्धौ माद्यन्ति स्मरदहन चक्षुर्मधुलिहा ललाटम् लावण्यद्युतिविमलमाभाति तव यत् द्वितीयम् तन्मन्ये मकुटघटितम् चन्द्रशकलम् विपर्यासन्न्यासादुभयमपि सम्भूय च मितः सुधालेपस्यूतिः परिणमतिराकाहिमकरः भ्रुवौ भुग्ने किञ्चित् भुवनभयभङ्गव्यसरिणी त्वदीये नेत्राभ्याम् मधुकररुचिभ्याम् द्रुतगुणम् धनुर्मन्ये सव्येतरकरगृहीतम् रतिपते प्रकोष्ठे मुष्टौ च स्थगयति निगूढान्तरमुमे अहः सूते सव्यम् तव नयनमर्कात्मकतया त्रिया माम् वामन्ते सृजति रजनीनायकतया तृतीया ते दृष्टिर्दरदरित हेमाम्बुजरुचिः समाधत्ते सन्ध्याम् दिवस दिशयोरन्तरचरी विशाला कल्याणी स्फुटरुचिरयोध्या कुवलयैः कृपाधारा धारा किमपि मधुरा भोगवतिका अवन्ती दृष्टिस्ते बहुनगर विस्तार विजया ध्रुवम् तत्तन्नामा व्यवहरण योग्या विजयते कवीनाम् सन्दर्भस्तबकमकरन्दैकरसिकम् कटाक्षाव्याक्षेपा भ्रमरकलभौ कर्णयुगलम् अमुञ्चम् तौ दृष्ट्वा तव नवरसास्वादतरलौ असूया संसर्गादलिकनयनम् किञ्चिदरुणम् शिवे शृङ्गाराद्रा तदितरजने कुत्सनपरा सरोषा गङ्गायाम् गिरिशचरिते विस्मयवती हराहिभ्यो भीता सरसिरुह सौभाग्यजननी सखीषुस्मे राते मयि जननि दृष्टिः सकरुणा गते कर्णाभ्यर्णम् गरुत इव पक्ष्माणि दलति पुराम् वेतुश्चित्तः प्रशमर
सत्त्वं बिभ्रत्कम इति गुणानां त्रयमिव पवित्रीकर्तुं न पशुपतिपराधीन हृदये दयामित्रैर्नेत्रैररुणधवलश्यामरुचिभिः न दशो नो गङ्गा तपनतनयेति ध्रुवममुम् त्रयाणां तीर्थानामुपनयसि संवेदमनघम् निमेषोन्मेषाभ्यां प्रलयमुदयं याति जगति तवेत्याहुः सन्तो धरणिधरराजन्यतनये त्वदुन्मेषाज्जातं जगदिदमशेषं प्रलयतः परित्रातुं शङ्के परिहृतनिमेषास्तवदृशः तवापर्णे कर्णे जपनयन वैशून्यचकिता निलीयन्ते तोये नियतमनिमेषाश्च परिका इयं च श्रीर्भद्रश्चदपुटकवाटं कुवलयम् जहाति प्रत्यूषे निशि च विघटय्य प्रविशति वृषाधागी यस्याधरदलितनीलोत्पलरुचा दवीयां सन्दीनं स्नपय कृपया मामपि शिवे अनेनायं धन्यो भवति न च ते हानिर्यता वने वा हर्मे वा समकर निपातो हिमकरः अरालं ते फालीयुगलमकराजन्यतनये न केशामादत्ते कुसुमशरकोदण्डकुतुकम् तिरश्चीनो यत्र श्रवणपदमुल्लङ्घ्य विलसन् अपाङ्गव्यासङ्गो दिशति शरसन्धानदिशनाम् स्फुरद्गण्डा भोगा प्रतिफलितताटङ्कयुगलम् चतुष्चक्रम् मन्ये तव मुखमिदं मन्मदरथम् यमारुह्य दृह्यद्यवनिरतमर्केन्दुचरणम् महावीरो मारः प्रभतपतये सज्जितवते सरस्वत्या सूक्तिरमृतलहरी कौशलहरी पिबन्त्या शर्वाणि श्रवणचुलुकाभ्यामविरलम् चमत्कारश्लाघाचरितशिरसः कुण्डलघनो जनत्कारैः सारैः प्रतिवचनमाचष्टैव ते असौ नासा वंशस्तु हिनगिरिवंशध्वजपटी त्वरीयो नेलीयः फलतु फलमस्माकमुचितम् वहन्त्यन्तर्मुक्ता शिशिरकरनिश्वासगलितम् समृद्ध्यायस्तासां बहिरपि स मुक्ता मणिधरः प्रकृत्या रक्तायास्तव सुदति दन्तश्च दरुचे प्रवक्ष्ये सादृश्यं जनयतु फलं विद्रुमलता न बिम्बं तद्बिम्बं प्रतिफलनरागादरुणितम् तुलामध्यारोढुं कथमिव न लज्जेत कलया स्मितज्योत्स्ना जालं तव वदन चन्द्रस्य पिबताम् चकोराणामासीदतिरसतया चञ्चुजडिमा अतस्ते शीतांशोरमृतलहरीणां नरुचयः पिबन्ति स्वच्छन्दं निशि निशि वृषं काञ्जिकधिया अविश्रान्तं प्रत्युर्गुणगणकथाम्रेडन जपा जपा पुष्पच्छाया तव जननि जिह्वा जयति सा यदग्रासीनाय स्फटिकदृशदच्च विमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा रणे जित्वा दैत्यानपहृत शिरस्त्रैकवचभिः निवृत्तैश्चण्डांशं त्रिपुरहर निर्माल्य विमुखैः विशाखेन्द्रोपेन्द्रैः शशि विशद कर्पूरशकला विलीयन्ते मातस्तव वदन ताम्बूलकबला विपञ्चा गायन्ति विविधमपदानं पशुपते त्वयारब्धे वक्तुं चलितशिरसा साधुवचने त्वदीयैर्माधुर्यैर
सुतम् कराग्रेण स्पृष्टम् तुहिनगिरिना वत्सलतया गिरीशेनोदस्तम् मुहुरधरपाणाकुलतया कराग्राह्यम् शम्भोर्मुखमुकुरवृन्दम् गिरिसुते कथम् कारम् भ्रूमस्तव चुबुकमौपम्यरहितम् भुजाश्लेषा नित्यम् पुरतमयितुम् कण्टकवती तव ग्रीवा दत्ते मुखकमलनालाश्रियमियम् स्वतः श्वेता काला गरुबहुलजम्बालमलिना मृणालीलालित्यम् वहति यददोहारलतिका गले रेखास्तिस्रो गतिगमकगीतैकनिपुणे विवाहव्यानन्दम् प्रगुणगुणसङ्ख्या प्रतिभुवः विराजन्ते नानाविधमधुररागाकरभुवाम् त्रयाणाम् ग्रामाणाम् स्थितिनियमसीमानैव ते मृणाली मृद्वीनाम् तव भुजलतानाम् चतुर्षृणाम् चतुर्भिः सौन्दर्यम् सरसिजभवः स्तौतिवदनैः नरेभ्यः सन्त्रस्यम् प्रथममदनादन्तकरिपो चतुर्णाम् शीर्षाणाम् सममभयहस्तार्पणधिया नकानामुद्योतैर्नवनलिनरागाम् विहसताम् कराणाम् ते कान्तिम् कथय कथयामः कथमुमे कयाचिद्वा साम्यम् भजतु कलया हंसकमलम् यदि क्रीडा लक्ष्मी चरणतललाक्षारसचनम् समम् देवि स्कन्दम् विभवदन पीतम् स्तनयुगम् तवेदम् नम् येदम् हरतु सततम् प्रस्नुतमुखम् यदा लोक्याशङ्का कुलितहृदयो हासजनकः स्वकुम्भौ हेरम्बम् परिमृशति हस्तेन जडति अमूते वक्षोजामृतरसमालिक्यकुतुपौ न सन्देहः स्कन्दो नगपतिपताके मनसि नः पिबन्तौ तौ यस्मादविदितवधू सङ्गरसिकौ कुमारावद्यापि विरदवदना क्रौञ्चदलनौ वहत्यम्बस्तम्भे रमदनुजकुम्भः प्रकृतिभिः समारब्धाम् मुक्तामणिभिरमलाम् हारलतिकाम् कुजा भोगो बिम्बादररुचिभिरन्तः शबलिताम् प्रतापव्यामिश्राम् पुरगमयितुम् कीर्तिमिव ते तव स्तन्यम् मन्ये धरणिधर कन्ये हृदयतः पयः पारावारा परिवहति सारस्वतमिव द्रयावत्या दत्तम् द्रविडशिशुरास्वाद्य कवयत् कवीनाम् प्रौढानाम् मदनिकमनीयः कवयिता अरक्रोधज्वाला वरिभिरवलीढेन वपुषा गभीरे नाभि सरसि कृतसङ्गो मनसिजः समुत्तस्तौ तस्मादचलतनये धूमलतिका जनस्ताम् जानीते तव जननि रोमावलिरिति यदेतत्कालिन्दी तनुनरचरङ्गाकृति शिवे कृशे मध्ये किञ्चिज्जननि तव यद्भाति सुधियाम् विमर्धादन्योन्यम् कुचकलशयोरन्तरगतम् तनूभूतम् व्योम प्रविशति वनाभिम् कुहरिणी स्थिरो गङ्गावर्तस्तनमुकुलरोमावलिलता कलाबालम् कुण्डम् कुसुमशरतेजो हुतभुजः रते लीलागारम् किमपि तव नाभिर्गिरिसुते विलद्वारम् सिद्धे जीर्षनयनानाम् विजयते निसर्गक्षीणस्य स्तनतटभरेण क्लमजुषो नमस्मूर्तेर्नारी तिलकशनकैः सुप्यत इव चिरन्ते मध्यस्य त्रुटिततटनीतीरतरुणा समावस्थास्तेनो भवतु कुशलम्
घटितकूर्पासविदुरौ पशन्तौ दोर्मूले कनककलशाभौ कलयता तमत्रातुम् भङ्गादलमिति वलग्नम् तनुभुवा त्रिदानद्दम् देवी त्रिवलिलवलीवल्लिविरिवा गुरुत्वम् विस्तारम् क्षितिधरपतिः पार्वति निजात् नितम्बादाच्छिद्यात् परिहरणरूपेण निदते हतस्ते विस्तीर्णो गुरुरयमशेषाम् वसुमतीम् नितम्बम् प्राग्वारस्तगयति लघुत्वम् नयति च करीन्द्राणाम् शुण्डम् कनककदलीकाण्डपटलीम् उभाभ्यामोरुभ्यामुभयमपि निर्जित्य भवति सुहृत्ताभ्याम् पत्युः प्रणति कठिनाभ्याम् गिरिसुते विधिज्ञे जानुभ्याम् विबुधकरिकुम्भद्वयमसि पराजेतुम् रुद्रम् द्विगुणशरगर्भौ गिरिसुते निषङ्गौ जङ्घेते विषमविशिको बाणमकृता यदग्रे दृश्यन्ते दशशरफलाः पादयुगली नखाग्रच्छन्मानः सुरमकुटशानैकनिशिताः श्रुतीनाम् मूर्धानो ददति कवयौ शेखरतया ममापेतौ मातः शिरसि दयया देहि चरणौ ययोपाद्यम् पादः पशुपतिजटाजूटतटिनी ययो लाक्षा लक्ष्मीररुणहरिचूडामणिरुचिः नमो वाकम् रूमो नयनरमणीयाय पदयोः तवास्मै द्वन्द्वाय स्फुटरुचिरसालक्तकवते असूयत्यत्यन्तम् यदभिहननाय स्पृहयते पशूनामीशान प्रमदवनकङ्केलितरवे मृषा कृत्वा गोत्रस्थलनमत वैलक्षणमितम् ललाटे भर्तारम् चरणकमले ताडयति ते चिरादन्तः शल्यम् दहनकृतमुन्मूलितवता तुलाकोटिक्वानैकिलिकिलितमीशानरिपुना हिमानी हन्तव्यम् हिमगिरिनिवासैकचतुरौ निशायाम् निद्राणाम् निशिचरमभागे च विशदौ वरम् लक्ष्मीपात्रम् श्रियमतिसृजन्तौ समयिनाम् सरोजम् तत्पादौ जननि जयतश्चित्रमिह किम् पदम् ते कीर्तीनाम् प्रपदमपदम् देवि विपदाम् कथम् नीकम् सद्युः कठिनकमटीकर्परतुलाम् कथम् वा वाणिभ्यामुपयमनकाले पुरविदा यदादायम् न्यस्तम् दृशति दयमानेन मनसा नखेनाकस्त्रीणाम् करकमलसङ्कोचशशिभिः तरूणाम् दिव्यानाम् हसत इव ते चण्डिचरणौ फलानि स्वस्तेभ्यः किसलय कराग्रेण ददताम् दरिद्रेभ्यो भद्राम् श्रियमनिशमानाय ददतौ ददाने दीनेभ्यः श्रियमनिशमाशानुसदृशीम् ममन्दम् सौन्दर्यम् प्रकरमकरन्दम् विकिरति तवास्मिन् मन्दारस्तबकसुभगे यातु शरणे निमज्जन्मज्जीवः करणशरणः षट्चरणताम् पदन्यासः क्रीडा परिचयमिवारब्धुमनसः सलन्तस्ते केलम् भवनकलहंसा न जगति अतस्तेषाम् शिक्षाम् सुभगमणिमञ्जीररहितचलात् आचक्षाणम् चरणकमलम् चारुचरिते गतास्ते पञ्चत्वम् द्रुहिण हरिरुद्रेश्वर वृतः शिवस्वच्छाया कपटघटित प्रच्छदपटः त्वदीयानाम् वासम् प्रतिफलन रागारुणतया शरीरः शृङ्गारो रस इव दृशाम् दोग्धि कुतुकम् अरालाकेशेषु प्रकृति सरला मन्दहसिते शिरीशाभाच
चित्ते दृशदुपलशोभाकुचतटे वृषं तन्वी मध्ये मृदुरुरसिजारोह विषये जगत्रातुं शम्भोर्जयति करुणा काचिदरुणा कलङ्कः कस्तूरी रजनिकरबिम्बं जलमयम् कलाभिः कर्पूरैर्मरकतकरण्डं निबिडितम् अतस्वद्भोगेन प्रतिदिनमिदं रिक्तकुहरम् विर्भूयो भूयो निबिडयति नूनं तव कृते पुरा रातेरन्तः पुरमसि ततः स्वच्चरणयो सपर्या मर्यादा तरलकरणानाम सुलभा तदा हेते नीता शतमखमुखा सिद्धिमतुलाम् तव द्वारोपान्तस्थितिविरनिमाद्याभिरमरा कलत्रं वै धात्रं कति कति भजन्ते न कवयः श्रियो देव्या को वा न भवति पतितैरपि धनैः महादेवं हित्वा तव सति सती नाम शरमे कुजाभ्यामासङ्गः पुरवकतरोरप्यसुलभः गिरामाहुर्देवीं द्रुहिण गृहिणीमागमविदो हरे पत्नीं पद्मां हरसहचरीमद्रितनयाम् तुरीया कापि त्वं दुरधिगमनिस्सीम महिमा महामाया विश्वं भ्रमयसि परब्रह्म महिषी कदा काले माता कथय कलितालक्तकरसम् पिबेयं विद्यार्थी तव चरण निर्जेजन जलम् प्रकृत्या मूकानामपि च कविता कारणतया कदा दत्ते वाणी मुखकमलताम्बूलरसताम् सरस्वत्या लक्ष्म्या विधिहरिसपत्नो विहरते रते पातिव्रत्यं शिथिलयति रम्येण वपुषा चिरञ्जीवन्नेव क्षपितपशुपाशां व्यतिकरः परानन्दाधिक्यं रसयति रसं तद्भजनवान् प्रदीपज्वालाभिर्दिवसकरनीराजनविधि सुधासूते चन्द्रोपलजललवैरव्यरचना स्वकीयैरम्भोभिः सलिलनिधि साहित्यकरणम् त्वदीयाभिर्वाग्भिस्तव जननि वाचां स्तुतिरियम् त्वदीयाभिर्वाग्भिस्तव जननि वाचां स्तुतिरियम् त्वदीयाभिर्वाग्भिस्तव जननि वाचां स्तुतिरियम्